सौराष्ट्रदेशे विशदेतिरम्ये ज्योतिर्मयं चन्द्रकला वतं सं भक्तिप्रदाना यकृपावतीर्णम् तं सोमनाथं शरणं प्रपद्ये तं सोमनाथं शरणं प्रपद्ये श्रीशैलशृङ्गे विबुधातिसङ्गे तुलाद्रितुङ्गे अपि मुदा वसन्तम् तामर्जनं मल्लिकपूर्वमेकं न मामि संसारसमुन्द्रशेतुं नमामि संसारसमुन्द्रशेतुम् अवन्तिकायां विहितावतरम् मुक्तिप्रदानाय च सज्जनानम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशं वन्दे महाकालमहासुरेशम् कावेरिकानर् मदयोपवित्रे समागमे स जनतारणाय सदयेव मान्धा त्रिपुरे वसन्तम् ॐकार शिव मे कमीडे ॐकारमिष शिव कमीडे पुरवोत्तरे प्रज्वलिका निधाने सदा वसन्तं गिरिजा समेतम् सुरा सूरा, धितपादपद्मं श्रीवैद्यनाथं तमहं नमामि श्रीवैद्यनाथं तमहं नमामि याम्ये सदङ्गे नगरे तिरम्ये विभूषिताङ्गं विविधैश्च भोगे सदभाक्तिमुक्ति प्रदमी समेकं श्रीनागनाथं शरणं प्रपद्ये श्रीनागनाथं शरणं प्रपद्ये महाद्रिपार्श्वे चतटे रमन्तं सम्पूज्यमानं सततं मुनिन्द्रये सुरासुरैर्यक्षमहोरगाढ्ये केदारमीशं शिवमे कमीडे केदारमीशं शिवमे कमीण्डे संहादृशिरिषे विमले वसन्तं गोदावरितिरपवित्रदेशे यद्दर्शनात्पातकमाशुनाशम् प्रयाति तं त्रं समीडे समिडे प्रयाति तन्त्र्यं बकमि समिडे सुताम्रपरणि जलरासियोगे निबद्यसेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि रामेश्वराख्यं नियतं नमामि यमदा किनी सा किनी समाजे निसेव्यमानं पिसिताशनैश्च सदेव हिमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि तं शङ्करं भक्तहितं नमामि सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वारानशीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये इलापुरेरं्यविशालकेऽस्मिन् सम्मुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावम् ग्रीणेश्वराख्यं शरणं प्रपद्ये ग्रीणेश्वराख्यं शरणं प्रपद्ये ज्योतिर्मयद्वादशलिङ्गकानां शिवात्मनां प्रोक्तमिदं क्रमेण अस्त्रोत्वं पठित्वा मनुजोऽभक्त्या फलं तदा लोक्यनिजं भजे च फलं तदा लोक्यनिजं भजे च